శ్రీ గణేశ సహస్రనామ స్తోత్రం. ఓం గణేశ్వరో గణక్రీడో గణనాథో గణాధిపః ఏకదంతో వక్రతుండో గజవక్త్రో మహోదరః లంబోదరో ధూమ్రవర్ణో వికటో విఘ్ననాయకః సుముఖో దుర్ముఖో బుద్ధో విఘ్నరాజో గజాననః భీమః ప్రమోద ఆనందో సురానందో మదోత్కటః హేరంబశంబరశంభుః లంబకర్ణో మహాబలః నందనాలంపటో భీమః మేఘనాథో గణంజయః వినాయకో విరూపాక్షో ధీరశూరో వరప్రదః మహాగణపతిర్బుద్ధిప్రియో క్షిప్రప్రసాదనః రుద్రప్రియో గణాధ్యక్షో ఉమాపుత్రో అఘనాశనః కుమారగురు ఈశానపుత్రో మూషకవాహనः సిద్ధిప్రదः సిద్ధిపతిः సిద్ధిः సిద్ధివినాయకः విఘ్నోత్తుంగభుజో సింహవాహనో మోహినీప్రియः కటికంఠో రాజపుత్రः शकलः సంమితామితः కూష్మాండగణసంభూతः దుర్జయో ధూర్జయో జయः భూపతిర్భువనేశశ్చ భూతానాం పతిరవ్యయः విశ్వకర్తా విశ్వముఖः విశ్వరూపో నిధిర్ఘృణः కవిం కవీనాం వృషభో బ్రహ్మణ్యో బ్రహ్మణస్పతిः జ్యేష్ఠరాజో నిధిపతిः నిధిప్రియపతిప్రియः హిరణ్మయపురాంతస్థో సూర్యమండలమధ్యగः कराहतिध्वस्तसिन्धुसलिलो पूषदन्तभित् उमाङ्गकेळिकुतुकी मुक्तिदः कुलपालकः किरीटी कुण्डलीहारी वनमाली मनोमयः वैमुख्यहतदृश्यश्रीः पादाहत्याजितक्षितः सद्यो जातः स्वर्णभुजः मेखली दुर्निमित्तहृत् दुःस्वप्नहृत्प्रहसनो गुणीनादप्रतिष्ठितः सुरूपः सर्वनेत्राधिवासो वीरासनाश्रयः पीताम्बरः खड्गधरो खण्डेन्दुकृतशेखरः चिन्त्राकश्यामदशनो फालचन्द्रश्चतुर्भुजः योगाधिपो तारकस्थो पुरुषो गजकर्णकः गणाधिराजो विजयस्थिरो गणपतिध्वजी देवदेवस्मरप्राणदीपको वायुकीलकः विपश्चिद्वरदो नादो नादभिन्नबलाहकः वराहवदनो मृत्युञ्जयो व्याघ्राजिनाम्बरः इच्छाशक्तिधरो देवत्राता दैत्यविमर्दनः शम्भुवक्त्रोद्भवः शम्भुकोपघ्नः शम्भुहास्यभूः शम्भुतेजः शिवाशोकहारी गौरी सुखावहः उमाङ्गमलजो गौरी तेजो भूस्वर्धुनीभवः यज्ञकायो महानादो गिरिवर्षसुभाननः सर्वात्मा सर्वदेवात्मा ब्रह्ममूर्ध्ना ककुच्छ्रुतिः ब्रह्माण्डकुम्भचिद्व्योमफालः सत्यशिरोरुहः जगज्जन्मलयोन्मेषनिमेषोऽग्न्यर्कसोमदृक् गिरीन्द्रैकरथो धर्मः धर्मिष्ठो नाम बृंहितः ग्रहर्क्षदशनो वाणी जिह्वो वासवनासिकः कुलाचलांसः सोमार्कघण्टो रुद्रशिरोधरः नदीनदभुजः सर्पाङ्गुलिको तारकानखः भ्रूमध्यसंस्थितकरो ब्रह्मविद्यामदोत्कटः व्योमनाभः श्रीहृदयो मेरो पृष्ठोर्णवोदरः कुक्षिस्थयक्षगन्धर्वरक्षः किन्नरमानुषः पृथ्वीकटिसृष्टिलिङ्गः शैलोरुदग्रजानुकः पाताळजङ्घो मुनिपत्कालाङ्गुष्ठत्रयीतनुः ज्योतिर्मण्डललाङ्गूलः हृदयालाननिश्चलः। हृत्पद्मकर्णिकाशायी वियत्केळिसरोरुहः। सद्भक्तध्याननिगणो पूजावारिनिवारितः। प्रतापी काश्यपसुतः गणपो विटपी बली। यशस्वी धार्मिकस्वोजाः प्रमथः प्रमथेश्वरः। चिन्तामणिद्वीपपतिः कल्पद्रुमवनालयः। रत्नमण्डपमध्यस्थो रत्नसिंहासनाश्रयः। तीव्रशिरोधृतपतः ज्वालिनीमौलिलालितः। नन्दानन्दितपीठश्रीः भोगदाभूषितासनः। सकामदायिनीपीठः स्फुरदुग्रासनाश्रयः। तेजोवती शिरोरत्नः सत्या नित्यवतंसितः। सविघ्ननाशिनी पीठः सर्वशक्त्यम्बुजालयः। लिपिपद्मासनाधारो वह्निधामत्रयालयः। उन्नतप्रपदो गूढगुल्फः संवृतपार्षिकः। पीनजङ्घश्लिष्टजानुः स्थूलो रूप्रोन्नमत्कटिः। निम्ननाभिः स्थूलकुक्षिः पीनवक्षाः बृहद्भुजः। पीनस्कन्धो कम्बुकण्ठो लम्बोष्ठो लम्बनासिकः। भग्नवामरदस्तुङ्गदक्षदन्तो महाहनुः। ह्रस्वनेत्रत्रयशूर्पकर्णो निबिडमस्तकः। स्तम्भकाकारकुम्भाग्रो रत्नमौलिर्निरङ्कुशः। सर्पहारकटीसूत्रः सर्पयज्ञोपवीतवान्। सर्पकोटीरकटको सर्पग्रैवेयकाङ्गदः। सर्पकक्षोदराबन्धो सर्पराजोत्तरीयकः। रक्तो रक्ताम्बरधरो रक्तमाल्यविभूषणः। रक्तेक्षणो रक्तकरो रक्तताल्वोष्ठपल्लवः। श्वेतः श्वेताम्बरधरो श्वेतमाल्यविभूषणः। श्वेतातपत्ररुचिरः श्वेतचामरवीजितः। सर्वावयवसम्पूर्णः सर्वलक्षणलक्षितः। सर्वाभरणभूषाढ्यः सर्वशोभासमन्वितः। सर्वमङ्गलमाङ्गल्यः सर्वकारणकारणः। सर्वदैककरशार्ङ्गी बीजापूरगदाधरः। इक्षुचापधरः शूली चक्रपाणिः सरोजभृत्। पाशे धृतोत्पलशाली मञ्जरीभृत्स्वदन्तभृत्। कल्पवल्लीधरो विश्वाभयदैककरो वशी। अक्षमालाधरो ज्ञानमुद्रावान्मुद्गरायुधः। पूर्णपात्रीकम्बुधरो विधूतारिसमूहकः। मातुलुङ्गधरोच्यूतकलिकाभृत्कुठारवान्। पुष्करस्थस्वर्णघटी पूर्णरत्नाभिवर्षकः। भारतीसुन्दरीनाथः विनायकरतिप्रियः। महालक्ष्मीप्रियतमः सिद्धलक्ष्मीमनोहरः। रमारमेशपूर्वाङ्गः दक्षिणो मामहेश्वरः। महीवराहवामाङ्गरतिकन्दर्पपश्चिमः। आमोदमोदजननस्वप्रमोदप्रमोदनः। समेधितसमृद्धश्रीः बुद्धिसिद्धिप्रवर्तकः। दत्तसौमुख्यसुमुखः कान्तिकन्दलिताश्रयः। मदनावत्याश्रिताङ्घ्रिः कृतवैमुख्यदुर्मुखः। विघ्नसम्पल्लतोपघ्नः सदोन्निद्रमदद्रवः। विघ्नकृन्निघ्नचरणो द्राविणीशक्तिसत्कृतः। तीव्राप्रसन्ननयनो ज्वालिनीपालनैकदृक्। मोहिनी मोहनो भोगदायिनी कान्तिमण्डितः। कामिनी कान्तवक्तश्रीरधिष्ठितवसुन्धरः। वसुधारा मनोमोदमहाशङ्खनिधिप्रभुः। नमद्वसुमती मौलिमहापद्मनिधिप्रभुः। सर्वसद्गुरुसंसेव्यः शोचिष्केशहृदाश्रयः। ईशानमूर्धा देवेन्द्रशिखः पवननन्दनः। उग्रः प्रत्यग्रनयनो दिव्यास्त्राणां प्रयोगवान्। ऐरावतादिसर्वाशावारणावरणप्रियः। वज्राद्यस्त्रपरीवारो गणचण्डसमाश्रयः। जयो जयपरीवारो विजयो विजयावहः। अजितार्चितपादाब्जः नित्या नित्यावतंसितः। विलासिनी कृतोल्लासः सौन्दर्यमण्डितः। अनन्तानन्तसुखदः सुमङ्गलसुमङ्गलः। इच्छाशक्तिज्ञानशक्तिक्रियाशक्तिनिषेवितः। सुभगा संश्रितपदः ललिता ललिताश्रयः। कामिनी कामनः कामः मानिनी केळिलालितः। सरस्वत्याश्रयो गौरीनन्दनः श्रीनिकेतनः। गुरुगुप्तपदो वाचा सिद्धो वागेश्वरेश्वरः। नलिनी कामुको वामा रामा ज्येष्ठा मनोरमः। रौद्री मुद्रितपादाब्जः हुम्बीजस्तुङ्गशक्तिकः। विश्वादिजननत्राणः स्वाहा शक्तिः सकीलकः। अमृताब्धिकृतावासः मदघूर्णितलोचनः। उच्छिष्टगण उच्छिष्टगणेशो गणनायकः। सार्वकालिकसंसिद्धिः नित्यशैव दिगम्बरः। अनपायोऽनन्तदृष्टिरप्रमेयो जरामरः। अनाविलो प्रतिरथो अच्युतो अमृताक्षरः। अप्रतर्क्ष्योऽक्षयो जय्यो अनाथश्च अनामयः। अमोघसिद्धिरद्वैतो अघोरो प्रतिमाननः। अनाकारोऽभिभूम्यग्निबलघ्नो व्यक्तलक्षणः। आधारपीठ आधार आधाराधेयवर्जितः। आखुवाहनकेत्वाशापूरकाखुमहारणः। इक्षुसागरमध्यस्थः इक्षुभक्षणलालसः। इक्षुचापेतिरेकश्रीः इक्षुचापनिषेवितः। इन्द्रगोपसमानश्रीरिन्द्रनीलसमद्युतिः। इन्दीवरदळश्यामः इन्दुमण्डलनिर्मलः। इन्द्रप्रिय इडाभाग इडाधाम्नेन्दिराप्रियः। इक्ष्वाकुविघ्नविध्वंसी इति कर्तव्यतेप्सितः। ईशानमौलिरीशान ईशानसुत ईशखः। ईषणत्रयकल्पान्त ईहामात्रविवर्जितः। उपेन्द्र उडुभृन्मौलिरुडेरकबलिप्रियः। उन्नतानन उत्तुङ्ग उदरस्त्रिदशाग्रणीः। ऊर्जस्वानुज्ज्वलतनु ऊहोपोहदुरासदः। ऋग्यजुस्सामसम्भूतबुद्धिसिद्धिप्रवर्तकः। ऋजुचित्तैकसुलभः ऋणत्रयविमोचनः। स्वभक्तविघ्ननाशश्च सुरद्विक्षक्तिलोपकृत्। विमुखार्चा विलुप्तश्रीः लुता विस्फोटनाशनः। एकारपीठमध्यस्थ एकपादकृतासनः। एजिताखिलदैत्यश्रीरेजिताखिलसंश्रयः। ऐश्वर्यनिधिरैश्वर्य ऐहिकामुष्मिकप्रदः। ऐरं मदसमोन्मेष ऐरावतनिभाननः। ओंकारवाच्य ओंकार ओजस्वानोषधीपतिः। औदार्यनिधिरौद्धत्यधुर्य औन्नत्यविग्रहः। सुरनागानामङ्कुशश्च सुरविद्विषामङ्कुशः। असमस्तविसर्गान्तपादेषु परिकीर्तितः। कमण्डलुधरः कल्पोकपर्दीकलभाननः। कर्मसाक्षी कर्मकर्ता कर्मा कर्मफलप्रदः। कदम्बकोरकाकारो कूष्माण्डगणनायकः। कारुण्यदेहः कपिलः कथको कोटिसूत्रभृत्। खर्वो खड्गप्रियो खड्गी खतान्तस्थः खनिर्मलः। खर्वाटशृङ्गनिलयो खट्वाङ्गी खदुरासदः। गणाढ्यो गहनो गम्यो गद्यपद्यसुधार्णवः। गद्यगानप्रियो गर्जः गीतगीर्वाणपूर्वजः। गुह्याचाररतो गुह्यः गुहागमनिरूपितः। गुहाशयो गुहाब्धिस्थो गुरुगम्यो गुरोर्गुरुः। घण्टाघर्घरिकामाली घण्टकुम्भो घटोदरः। चण्डश्चण्डीश्वरश्चण्डी चण्डेशश्चण्डविक्रमः। चराचरपिता चिन्तामणिचर्वणलालसः। छन्दश्छन्दो वपुश्छन्दो दुर्लक्ष्यो छन्दविग्रहः। जगद्यो निर्जगत्साक्षि जगदीशो जगन्मयः। जपो जपपरो जप्यो जिह्वा सिंहासनप्रभुः। झलज्झलोल्लसद्दानझङ्कारिभ्रमराकुलः। टङ्कारस्फारसंवारानुकारिमणिनूपुरः। तापत्रयनिवारी च सर्वमन्त्रैकसिद्धिदः। डिण्डिमुण्डो डाकिनीशो डामरो डिण्डिमप्रियः। ढक्कानिनादमुदितो ढौको ढुण्ढिविनायकः। तत्त्वानां परमस्तत्त्वज्ञेयो तत्त्वनिरूपितः। तारकान्तरसंस्थानस्तारकस्तारकान्तकः। स्थाणुस्थाणुप्रियस्थाता स्थावरो जङ्गमो जगत्। दक्षयज्ञप्रमथनो दाता दानवमोहनः। दयावान् दिव्यविभवो दण्डहृद्दण्डनायकः। दन्तप्रभिन्नाभ्रमलो दैत्यवारणदारणः। दंष्ट्रालग्नद्विपघटो देवार्धं मृगजाकृतिः। धनधान्यपतिर्धन्यो धनदो धरणीधरः। ध्यानैकप्रकटो ध्येयः ध्यानो ध्यानपरायणः। नन्द्यो नन्दिप्रियो नादो नादमध्यप्रतिष्ठितः। निष्कळो निर्मलो नित्यो नित्या नित्यो निरामयः। परं व्योम परं धाम परमात्मा परं पदः। परात्परः पशुपतिः पूर्णमोदकसारवान्। पूर्णानन्दो परानन्दो पुराणपुरुषोत्तमः। पद्मप्रसन्ननयनो प्रणताज्ञानमोचनः। प्रमाणप्रत्ययातीतो प्रणतार्तिनिवारणः। फलहस्तो फणिपतिः फेत्कारफणितप्रियः। बाणार्चिताङ्घ्रियुगलो बाणकेळीकुतूहली। ब्रह्मा ब्रह्मार्चितपदो ब्रह्मचारी बृहस्पतिः। बृहत्तमो ब्रह्मपरो ब्रह्मण्यो ब्रह्मवित्प्रियः। बृहन्नादाग्र्यचीत्कारो ब्रह्माण्डावलिमेखलः। भ्रूक्षेपदत्तलक्ष्मीको भर्गो भद्रो भयापहः। भगवान् भक्तिसुलभो भूतिदो भूतिभूषणः। भव्यो भूतालयो भोगदाता भ्रूमध्यगोचरः। मन्त्रो मन्त्रपतिर्मन्त्री मदमत्तमनोरमः। मेखलावान् मन्दगतिः मतिमत्कमलेक्षणः। महाबलो महावीरो महाप्राणमहामनाः। यज्ञो यज्ञपतिर्यज्ञगोप्ता यज्ञफलप्रदः। यशस्करो योगगम्यो याज्ञिको याजकप्रियः। रसो रसप्रियो रस्यो रञ्जको रावणार्चितः। रक्षो रक्षाकरो रत्नगर्भो राज्यसुखप्रदः। लक्षो लक्षप्रदो लक्ष्यो लयस्थो लड्डुकप्रियः। लास्यप्रियो लास्यपदो लाभकृल्लोकविश्रुतः। वरेण्यो वह्निवदनो वन्द्यो वेदान्तगोचरः। विकर्ता विश्वतश्चक्षुः विधाता विश्वतोमुखः। वामदेवो विश्वनेता वज्री वज्रनिवारणः। विश्वबन्धनविष्कम्भधारो विश्वामरप्रभुः। शब्दब्रह्मशमप्राप्यो शम्भुशक्तिगणेश्वरः। शास्ता शिखाग्रनिलयो शरण्यो शिखरीश्वरः। षड्ऋतुकुसुम।